नमस्कारः स्वागतम् अत्र भवतां सर्वेषाम् अस्मिन् संस्कृत वार्ता प्रसारणे अहमस्मि विभाविष्टः सम्प्रति अद्यतन वार्ताः राष्ट्रीय जनतांत्रिक संयुति शासनस्य एक वर्ष पूर्ति अवसरे प्रधानमंत्री राष्ट्राय संदिशति यस्मिन् गतैक वर्षस्य उपलब्धिभरं प्रस्तुतवन् श्री मोदी ब्रूते यत् प्रशासनम् समाजस्य प्रत्येकं वर्गस्य जनेभ्यः सर्वविध सौविध्योपपादनाय नैका योजनाः समारब्धवत् सममेव च प्रशासनेन भ्रष्टाचार विहीनं कुशलं च शासनं सुनिश्चितम् दिल्ल्यां नरेन्द्र मोदिनो नेतृत्वे निर्मितस्य राष्ट्रीय जनतांत्रिक संयुति प्रशासनस्य एक वर्ष पूर्ति ह्यो अभवत् अवसरे अस्मिन् प्रधानमंत्री मथुरायां नगला चंद्रभान ग्रामं प्राप्तः ग्रामोऽयं भाजपा जनसंघयो प्रणेतुः विचारकस्य च पंडित दीनदयाल उपाध्यायस्य जन्मभू वर्तते यत्र श्री मोदिना पंडितोपाध्याय श्रद्धांजलिः समर्पितः विशाला जनसभा च संबोधिता अस्याम जनसभायां प्रधानमंत्रिणा स्वीय प्रशासनस्य गत एक वर्षीयं उपलब्धिजातं जनताः प्रति प्रस्तुतम् प्रधानमंत्री श्री मोदी अद्य कृषकेभ्यः एकस्याः विशिष्टायाः कृषक दृश्य प्रसारण वाहिन्याः शुभारंभं विधास्यति सूचना प्रसारण मंत्री अरुण जेटली ब्रूते यद् इयं दृश्य प्रसारण वाहिनी कृषकेभ्यः कृष्यर्थं नूतन प्रविधीनां ऋतुपूर्वानुमानस्य च विषये विवरणं सुलभायष्यति श्री मोदी नवदिल्ल्याः विज्ञान भवने दृश्य प्रसारण वाहिनीं इमाम उद्घाटयिष्यति प्रशासनेन निर्णीतं यत् स्वीय एकवर्ष पूर्ति अवसरे प्रशासनं मंत्रिणश्च स्वीय सकलोपलब्धिभरं प्रस्तोतुं बृहत् स्तरे जनतां प्रति यास्यन्ति प्रस्तूयते तावत् एतद् विवरणम् श्री नरेन्द्र मोदिनः केन्द्र प्रशासनं स्वीयं प्रथमं वर्षपूर्तिमहं महतोल्लासेन बृहत् स्तरे आयोजयति यत्र स्वीयोपलब्धिजातं जनताः प्रति प्रापयितुं विविधाः कार्यक्रमाः समनुष्ठीयन्ते एतत् कार्यक्रम श्रृंखलायां विज्ञापन दृश्य प्रचार निदेशालय पक्षतः प्रदर्शन्यः प्रारब्धाः कुल मिलाके 60 शहर ऐसे होंगे 60 सिटीज जिसमें ये प्रदर्शनी लगेगी षष्टि संख्याकाः बहुसंचार माध्यमीय तंत्र प्रदर्शन्यः भागद्वये विभक्ताः सन्ति प्रथमे भागे मई मासस्य षड्विंशति दिनांकात् जून मासस्य प्रथमं दिनांकं यावद् राज्यानां राजधानीषु पुनश्च द्वितीये भागे जून मासस्य सप्तम दिनांकात् त्रयोदश दिनांकं यावद् विविध नगरेषु प्रदर्शन्यः आयोजयिष्यन्ते अस्मिन् क्रमे बृहत्स्तरे प्रदर्शनानि अपि आयोज्यन्ते येषाम् आरम्भोद्य प्रधानमन्त्रिणः प्रदर्शनेनाभूत् मई मासस्य पञ्चविंशतितः एकत्रिंशत् दिनांकं यावत् दलं जनकल्याणपर्व आयोज्य योजयति यत्र समेपि केन्द्रीय मन्त्रिणः दलसांसदाः मुख्यमन्त्रिणः विधायकाः दलस्य च केन्द्रराज्यकार्यालय पदाधिकारिणोऽपि प्रशासनस्योपलब्धिगणं गणयितुम् अशेषदेशयात्रां विदधति प्रशासनं स्वोपलब्धीनां प्रगतिपत्रमपि निर्माति यद्दलस्य दशकोटिसदस्येषु प्रदास्यते एतदतिरिच्य मन्त्रालयानाम् उपलब्धिषु पृथक्तया पुस्तिकापि प्रकाश्यते तीव्रगत्या आर्थिक प्रगतिः प्रशासनस्य महदुपलब्धिः वैब्रेंट इकोनॉमी इति समेधमानार्थ व्यवस्था उच्यते देशे निवेश परिवेशं रचयितुं जीविकां च सुलभायितुं प्रशासनं मेक इन इंडिया इति कार्यक्रमं दृढं प्रचालयति जनधन योजनाम् अतिरिच्य प्रशासनेन ऐदं प्राथम्येन निवृत्तिवेतन योजनात्रयं प्रारब्धं यत्र लक्षद्वय रूप्यकात्मिका दुर्घटना गोप सुरक्षात्मिका च प्रथमा प्रधानमंत्री सुरक्षा बीमा योजना अस्ति यस्य आगोप प्रदेयांशः प्रतिवर्षं 12 रूप्यकाणि अस्ति अन्ये योजने प्रधानमंत्री जीवन ज्योति बीमा योजना अटल पेंशन योजना च स्तः प्रधानमंत्रिणो भ्रष्टाचारहीनं पारदर्शि प्रशासनं स्वच्छ देश निर्मितये स्वच्छ भारत अभियान पुत्रीणां कृते च बेटी बचाओ बेटी पढ़ाओ अभियान इत्यभियाने
आरब्धवत्। अपरतः व्यापक सज्जा सज्जितं जनकल्याण पर्व आयोज्यते यत् प्रधानमन्त्रिणा मथुरातः प्रारब्धम्। आगामी काले सकलं दलं प्रशासनं च एतदर्थं संलग्नं भविष्यतः। वार्ता डीडी न्यूज। अपरतः प्रशासनं सीम सुरक्षा रतेभ्यः युव सैनिकेभ्यश्च सौविध्यं सुलभायितुं कृतसंकल्पं दृश्यते। वन रैंक वन पेंशन इत्यतयो याचने प्रशासनेन सपदि प्रवर्त्येते। डीडी न्यूज इति वार्तातंत्रं संभाषमाणः रक्षामंत्री मनोहर पर्रिकरः न्यगादीत् यत् प्रशासनेन विषयेऽस्मिन् घोषयितुं निर्णीतम्। प्रयासो अस्ति यत् मई मासस्य 26 दिनांके मोदी प्रशासनस्य प्रथम वर्षपूर्ति अवसरे घोषणेयं स्यात्। साम्प्रतम् एका विशिष्टा सूचना। डीडी न्यूज इत्यनेन सहायक संस्कृत संपादक, संस्कृत प्रवाचक, संस्कृत वार्ताहर प्रदेभ्यः आवेदनानि आमन्त्र्यन्ते। एतानि पूर्णतः अस्थायी पदानि विद्यन्ते। एतद् विषयकम् अधिकं विवरणं www.ddinews.gov.in इति अन्तर्जालात् अधिगन्तुं शक्यते। अस्य मासस्य 29 दिनांकः आवेदनार्थम् अन्तिमो दिवसः अस्ति। अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ता प्रसारणमेतत्। श्वनूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।